श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्री गुरुवायुपुरेश्वर अष्टोत्तरशतनामस्तोत्ररत्नं। पार्वती उवाच देवदेव महादेव महावैष्णवतल्लज जीववातु पुरेशस्य माहात्म्यम् अखिलं त्वया मन्त्रतन्त्ररहस्याढ्यैः सहस्राधिकनामभिः अद्य मे प्रेम भारेणो पन्यस्तमिदमद्भुतं महावैकुण्ठनाथस्य प्रभावमखिलं प्रभो सङ्गह्रेण श्रोतुमद्य त्वरायुक्तास्म्यहं प्रभो यस्य श्रवणमात्रेण जीववृन्देषु सर्वतः नातिकृच्छेन यत्नेन लसेयुः सर्वसिद्धयः तादृशं सुलभं स्तोत्रं श्रोतुमिच्छामि त्वन्मुखात्। ईश्वर उवाच महादेवी शिवे भद्रे जीववातपुरेशितुः माहात्म्यं वारिदो मग्रः पूरयामि त्वदीप्सितं पूर्वं यन्नाम सहस्रं तस्य देवस्य भाषितं तस्यादौ विजृम्भमाणैरष्टादिकशतेन तु नामर्भिर्निर्मितं स्तोत्रं सर्वसिद्धिविधायकं पठितुं नाम सहस्रम् अशक्ताः सन्ति ये शिवे तेषामर्थे स्तोत्रमेतत् सङ्गृहीतं फलप्रदम् अनुकूलौ देशकालौ यस्य स्तो जगतीहतु पठितव्यं तेन नाम सहस्रं यत्रतः शिवे आलस्य दूषिते चित्ते विश्वासरहिते तथा गुरुवातपुरेशस्य न हि मूर्तिः प्रसीदति गुरोरन्यत्र विश्वासी तथा वातपुरेशितुः कथमेतत् फलं प्रोक्तं यथा वदति गच्छति एव गुरुर्यस्य वैकुण्ठो यस्य दैवतं तस्य भक्तस्य नूनं हि स्तोत्रमेतत् फलिष्यति अद्य ते देवी वक्ष्यामि नाम्नामष्टोत्तरं शतं स्तोत्रराजमिमं पुण्यं सावधानमनाः शृणु स्तोत्रस्यास्य ऋषिः प्रोक्तो दक्षिणामूर्तिरीश्वरः छन्दोनुष्टु तथा देवो गुरुवायुपुरेश्वरः रमाशक्तिस्मरैर्बीजैः बीजशक्ति च कीलकं धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः मूलमन्त्रस्य पङ्गागै कराङ्गन्यासमाचरेत् महावैकुण्ठरूपेण ध्यातव्यात्र हि देवता इन्द्रनीलसमच्छायं पीताम्बरधरं हरिं शङ्कुचक्रगदा पद्मैर्लसद्बाहुं विचिन्तयेत् क्षीराम्बोधिस्तकल्पद्रुमवनविलसद्रत्युङ्गमण्टपान्ताः शङ्गं चक्रं प्रसूनं कुसुमशरयं चेच्छुको दण्डपाशौ हस्ताग्रैर्धारयन्तं श्रुणिमपि च गदां भूरमालिलिङ्गितं तं ध्यायेत् सिन्दूरकान्तिं विधिमुखविबुधैर्यमानं मुकुन्दम्। अथ अष्टोत्तरशतनामस्तोत्रं महावैकुण्ठनाथाख्यो महानारायणाभिधः तारश्रीशक्तिकन्दर्प चतुर्बीजकशोभितः गोपालसुन्दरीरूपः श्रीविद्यामन्त्रविग्रहः रमाबीजसमारम्भो हल्लेखासमलङ्कृतः मारबीजसमायुक्तो वाणीबीजसमन्वितः पराबीजसमाराध्यो मीनकेतनबीजकः तारशक्तिरमायुक्तः कृष्णाय पदपूजितः कादिविद्याद्यकूटाद्यो गोविन्दाय पदद्रयः कामराजाख्यकूटेशो गोपीजनसुभाषितः वल्लभाय पदप्रीतः शक्तिकूटविजृम्भितः वह्निजाया समायुक्तः परावाक्मदनप्रियः मायारमासु सम्पूर्णो मन्त्रराजा कलेबरः द्वादशावृतिचक्रेशो यन्त्रराजशरीरकः पिण्डगोपालबीजाढ्यः सर्वमोहनचक्रगः पक्षचरी मन्त्ररूपो मन्त्रात् मरसक्को गणः पञ्चाङ्गकमनुप्रीतः सन्धिचक्रसमर्चितः अष्टाक्षरी मन्त्ररूपो महिष्यष्टकसेवितः षोडशाक्षरमन्त्रात्मा कलानिधिकलार्चितः अष्टादशाक्षरी रूपो अष्टादशदलपूजितः चतुर्विंशतिर्नाथ
मगायन्त्रीमनुसेवितः चतुर्विशतिनाम शक्तिवृन्दनिषेवितः क्लीङ्कारबीजमध्यस्थः कामवीतिप्रपूजितः दान्त्रिं षदक्षरारूढो दान्त्रिं शब्दभक्तसेवितः पिण्डगोपालमध्यस्थः पिण्डगोपालवीतिगः वर्णमालास्वरूपाढ्यो मातृकावीतिमध्यगः पाशाङ्कुश द्विबीजस्थः शक्तिपाशस्वरूपकः पाशाङ्कुशीयचक्रेशो देवेन्द्रादिप्रपूजितः लिखितो पूर्जपत्रादौ क्रमाराधितवैभवः ऊर्ध्वरेखा समायुक्तो निम्नरेखाप्रतिष्ठितः सम्पूर्णमेरुरूपेण सम्पूजिते किलप्रदः मन्त्रात्मवर्णमालाभिः सम्यक् शोभितचक्ररात् श्रीचक्र बिन्दुमध्यस्थ यंत्र सम्राट्यरूपकः कामधर्मार्थफलदः शत्रुदस्युनिवारकः कीर्तिकान्तिधनारोग्य रक्षा श्री विजयप्रदः पुत्रपौत्रप्रदः सर्वभूतवेतालनाशनः कासापस्मारकुष्ठादि सर्वरोगविनाशकः त्वगादिधातुसम्बद्ध सर्वामयचिकित्सितकः डाकिन्यादिस्वरूपेण सप्तधातुषु निष्ठितः स्मृतिमात्रेण अष्टलक्ष्मी विश्रानविशारदः श्रुतिमौलिसामाराध्या महापाटुकलेबरः महापदावनिमध्यरमादिषोडशीद्विकः रमादिषोडशीयुक्तराजगोपद्वयान्वितः श्रीराजगोपमध्यस्थ महानारायणद्विकः नारायणाद्वायालीड महानृसिंहरूपकः लघुरूपमहापादुः महामाहसुपाटुकः महापदावनिध्यान सर्वसिद्धिविलासकः महापदावनिन्यास शताधिककलाष्टकः परमानन्दलहरी समारब्धकलान्वितः शताधिक कलान्तद्योची मध्यरन्नवैभवः शिर आदिब्रह्मरन्ध्रस्थानन्यस्त कलावलिः इन्द्रनीलसमच्चायः सूर्यस्पर्धिकिरीटकः अष्टमी चन्द्रबिभ्राजदलिकस्थलशोभितः कस्तूरीतिलकोद्भासी कारुण्याकुलनेत्रकः मन्दहासस् मनोहरी नभचम्पकनासिकः मकरकुण्डलद्वन्द्वसंशोभितकपोलकः श्रीवत्साङ्कितवक्षश्रीः वनमालाविराजितः दक्षिणोरः प्रदेशस्थ पराहट्कृतिराजितः आकाशवत्कृष्टशिष्टश्रीमध्यवल्ली शङ्खचक्रगदापद्मसम्भ्राजितचतुर्भुजः केयूराङ्कुदभूषाढ्यः कङ्कणालिमनोहरः नवरत्नप्रभापुञ्चरिताङ्गुलिभूषणः गुल्फावधिकसंशोभितपीतचेलप्रभान्वितः किङ्किणीनादसम्राजत् काञ्चीभूषणशोभितः विश्वशोभकरी श्रीकमकंसृणो रुद्धयान्वितः इन्द्रनीलश्च पत्रसम्पुटाकृतिजानुकः स्मरतु नाबललक्ष्मी कजाङ्गद्वया विराजितः मांसलघुल्फलक्ष्मीको महासौभाग्यसंयुतः ह्रीङ्कार तत्त्वसम्बोधिनूपुरद्वयराजितः आदिकूर्मावतार श्रीजयिष्णुप्रपदान्वितः नमज्जनतमो वृन्द विध्वंसकपदद्रयः नखज्योतिस्रालिशौशीर्य परविद्याप्रकाशः रक्तशुक्लप्रभामिश्र पाटुकाद्वयवैभवः दयागुणमहावाधिर्गुरुवायुपुरेश्वरः फलश्रुतिः इत्येवं कथितं देवी नाम्नां नष्टोत्तरं शतं गुरुवायुपुरेशस्य सर्वसिद्धिविधायकं कृष्णाष्टमी समारब्ध मासेनैकेन सिद्धिदं कृष्णाष्टमी समारभ्य यावदन्यासिताष्टमी तावत्कालं स्तोत्रमेतत् प्रत्यहं शतशः पठेत् मातृकापुटितं कृत्वा हित्वा लस्यं समङ्गुले एकान्तभक्तियुक्तो हि गुरुवायुपुरेश्वरे जीवन्नेव स भक्ताज्ञो माधवादिष्टतो भवेत् तप्तकाञ्चन
गौरेः तच्छरीरे सदालसन् गुरुवायुपुराधीशो भूतानि करिष्यति अत आवा महेश्वानि गच्छावः शरणं हितम् कारुण्यमूर्तिमीशनं गुरुवायुपुरेश्वरम् उङ्गामरेशतान्यस्मिन् पटले चिप्रसादने महावैकुण्ठनाथस्य गुरुवायुपुरेशितुः अष्टोत्तरशतं नाम्नां सर्वसिद्धिविलासकम् अध्यायं सप्तमं पूर्णमवधातं करोत्यु मे इति श्रीगुरुवायुपुरेश्वर अष्टोत्तरशतनामस्तोत्ररत्नं समाप्तम्।